हरि ओम हिरण्यवर्णा हरिणीं सुवर्णरजतस्त्रजाम चन्द्राहिरण्यमयीं लक्ष्मीं जातवेदोमे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्दयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवे शिल्मा देवी जुषतां कासोस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ति तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायश्च बाह्य अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वाणि नूद मे गृहात् गन्धद्वारां दुधाधर्षा नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहिं पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम् आपहस्त्रजन्तु स्निग्धानि चिक्लितवस मे गृहे नीचदेवीं नातरं श्रियं वासय मे कुले आर्द्रायः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्याहिरण्यमयीं लक्ष्मीं जातवेदोमे आवह आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्राहिरण्यमयीं लक्ष्मी जातवेदोमे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्दयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्च च श्रीकाम सततं जपेत पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यमलाभ्याम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे लभतां देवी सर्वकामांश्च देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पाद पद्ममयी सन्निधत्स्व पुत्रं पौत्रधनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मतं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे वैनतेय सोमं पिबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसीजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करि प्रसीद मह्यम्य विष्णुपत्नीं क्षमां देवी माधवी माधवप्रियं लक्ष्मीप्रिय सखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधात शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम् हरि ओम हिरण्यवर्णा हरिणीं सुवर्णरजतस्त्रजाम चन्द्राहिरण्यमयीं लक्ष्मीं जातवेदोमे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्दयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवे शिल्मा देवी जुषतां कासोस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ति तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्य
आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्य अलक्ष्मीः उपैतु मादेव सकः कीर्तिश्च मनिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वानिर्नुद मे गृहात् गन्धद्वारां दुधाधर्षा नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहिं पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम् आपहस्त्रजन्तु स्निग्धानि चिक्लितवस मे गृहे नीचदेवीं नातरं श्रियं वासय मे कुले आर्द्रायः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदु मे आवह आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रा हिरण्यमयीं लक्ष्मी जातवेदु मे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्दयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्च च श्रीकामः सततं जपेत पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यमलाभ्याम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे लभतां देवी सर्वकामांश देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पाद पद्ममयी सन्निधत्स्व पुत्रं पौत्रधनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मतं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे वैनतेय सोमं पीबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसीजनिलये सरोजहस्ते धवलतरांशुक गन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करि प्रसीद मह्यम्य विष्णुपत्नीं क्षमां देवी माधवी माधव प्रियं लक्ष्मीप्रिय सखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधात शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम् हरि ओं हिरण्यवर्णा हरिणीं सुवर्णरजतस्त्रजां चन्द्रा हिरण्यमयीं लक्ष्मीं जातवेदो मे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्दयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये शिल्मा देवी जुषतां कासोऽस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ति तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्य अलक्ष्मीः उपैतु मादेव सकः कीर्तिश्च मनिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वानिर्नुद मे गृहात् गन्धद्वारा
नन्दद्वारां दुधाधर्षा नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहिं पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम् आपहस्त्रजन्तु स्निग्धानि चिक्लितवस मे गृहे नीचदेवीं नातरं श्रियं वासय मे कुले आर्द्रायः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदुमे आवह आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रा हिरण्यमयीं लक्ष्मी जातवेदुमे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्दयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्च च श्रीकामः सततं जपेत पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यमलाभ्याम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे लभतां देवी सर्वकामांश देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पाद पद्ममयी सन्निधत्स्व पुत्रं पौत्रधनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मतं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे वैनतेय सोमं पिबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसीजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करि प्रसीद मह्यम्य विष्णुपत्नीं क्षमां देवी माधवी माधवप्रियं लक्ष्मीप्रिय सखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधात शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम् हरि ओं हिरण्यवर्णा हरिणीं सुवर्णरजतस्त्रजां चन्द्रा हिरण्यमयीं लक्ष्मीं जातवेदुमे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्दयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये शिल्मा देवी जुषतां कासोस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ति तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायश्च बाह्य अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वानिर्नुद मे गृहात् गन्धद्वारां दुधाधर्षा नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहिं पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम्
आपहस्त्रजन्तु स्निग्धानि चिक्लीत वसमे गृहे नीच देवीं नातरं श्रियं वासय मे कुले आर्द्रायः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदुमे आवह आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रा हिरण्यमयीं लक्ष्मी जातवेदुमे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्दयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्च च श्रीकामः सततं जपेत पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यमलाभ्याम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे लभतां देवी सर्वकामांश्च देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पाद पद्ममयी सन्निधत्स्व पुत्रं पौत्रधनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मतं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे वैनतेय सोमं पिबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसीजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करि प्रसीद मह्यम्य विष्णुपत्नीं क्षमां देवी माधवी माधवप्रियं लक्ष्मीप्रिय सखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधात शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम् हरि ओं हिरण्यवर्णा हरिणीं सुवर्णरजतस्त्रजां चन्द्रा हिरण्यमयीं लक्ष्मीं जातवेदुमे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्दयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवे शिल्मा देवी जुषतां कासोस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ति तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षत बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्य अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वानिर्नुद मे गृहात् गन्धद्वारां दुधाधर्षा नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहिं पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीं आपहस्त्रजन्तु स्निग्धानि चिक्लीत वसमे गृहे नीच देवीं नातरं श्रियं वासय मे कुले आर्द्रायः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदुमे आवह आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रा हिरण्यमयीं लक्ष्मी जातवेदुमे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्दयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं
सूक्तं पंचदशर्च च श्रीकाम सततं जपेत पद्मानने पद्म उरु पद्माक्षी पद्मसंभवे तन्मे भजसी पद्माक्षी येन सौख्यमलाभ्याम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे लभतां देवी सर्वकामांश देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पाद पद्ममयी सन्निधत्स्व पुत्रं पौत्रधनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मतं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे वैनतेय सोमं पीबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसीजनिलये सरोजहस्ते धवलतरांशुक गन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करि प्रसीद मह्यम्य विष्णुपत्नीं क्षमां देवी माधवी माधव प्रियं लक्ष्मीप्रिय सखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधात शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम् हरि ओम हिरण्यवर्णा हरिणीं सुवर्णरजतस्त्रजां चन्द्राहिरण्यमयीं लक्ष्मीं जातवेदोमि आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्दयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवे शिल्मा देवी जुषतां कासोस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ति तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्य अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वानिर्नुद मे गृहात् गन्धद्वारां दुधाधर्षा नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहिं पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम् आपहस्त्रजन्तु स्निग्धानि चिक्लितवस मे गृहे नीचदेवीं नातरं श्रियं वासय मे कुले आर्द्रायः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्याहिरण्यमयीं लक्ष्मीं जातवेदो मे आवह आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्राहिरण्यमयीं लक्ष्मी जातवेदो मे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्दयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पंचदशर्च च श्रीकाम सततं जपेत पद्मानने पद्म उरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यमलाभ्याम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे लभतां देवी सर्वकामांश देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पाद
पद्ममयी सन्निधत्स्व पुत्रं पौत्रधनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मतं करोतु मे धनं अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनं इन्द्रो बृहस्पतिर्वरुणं धनं अस्तु मे वैनतेय सोमं पिबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसीजनिलये सरोजहस्ते धवलतरांशुक गन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करि प्रसीद मह्यम्य विष्णुपत्नीं क्षमां देवी माधवी माधव प्रियं लक्ष्मीप्रिय सखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधात शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम् हरि ओम हिरण्यवर्णा हरिणीं सुवर्णरजतस्त्रजां चन्द्राहिरण्यमयीं लक्ष्मीं जातवेदोमे आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्दयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवे शिल्मा देवी जुषतां कासोस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ति तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्य अलक्ष्मीः उपैतु मादेव सकः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वानिर्नुद मे गृहात् गन्धद्वारां दुधाधर्षा नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहिं पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम् आपहस्त्रजन्तु स्निग्धानि चिक्लितवस मे गृहे नीचदेवीं नातरं श्रियं वासय मे कुले आर्द्रायः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्याहिरण्यमयीं लक्ष्मीं जातवेदो मे आवह आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्राहिरण्यमयीं लक्ष्मी जातवेदो मे आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्दयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्च च श्रीकामः सततं जपेत पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यमलाभ्याम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे लभतां देवी सर्वकामांश्च देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पाद पद्ममयी सन्निधत्स्व पुत्रं पौत्रधनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मतं करोतु मे धनं अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनं इन्द्रो बृहस्पतिर्वरुणं धनं अस्तु मे वैनतेय सोमं पिबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो
नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसीजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करि प्रसीद मह्यम्य विष्णुपत्नीं क्षमां देवी माधवी माधवप्रियं लक्ष्मीप्रिय सखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधात शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम् हरि ओं हिरण्यवर्णा हरिणीं सुवर्णरजतस्त्रजां चन्द्राहिरण्यमयीं लक्ष्मीं जातवेदोमे आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्दयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवे शिल्मा देवी जुषतां कासोस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ति तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायश्च बाह्य अलक्ष्मीः उपैतु मादेव सकः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वाणि नुद मे गृहात् गन्धद्वारां दुधाधर्षा नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहिं पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम् आपहस्त्रजन्तु स्निग्धानि चिक्लितवस मे गृहे नीचदेवीं नातरं श्रियं वासय मे कुले आर्द्रायः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्याहिरण्यमयीं लक्ष्मीं जातवेदोमे आवह आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्राहिरण्यमयीं लक्ष्मी जातवेदोमे आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्दयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्च च श्रीकामः सततं जपेत पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यमलाभ्याम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे लभतां देवी सर्वकामांश देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पाद पद्ममयी सन्निधत्स्व पुत्रं पौत्रधनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मतं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे वैनतेय सोमं पिबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसीजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करि प्रसीद मह्यम्य विष्णुपत्नीं क्षमां देवी माधवी माधवप्रियं लक्ष्मीप्रिय सखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी
लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधात् शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम्। हरि ओम हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां चन्द्राहिरण्यमयीं लक्ष्मीं जातवेदोमे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्दयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवे शिल्मा देवी जुषतां कासोस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ति तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायश्च बाह्य अलक्ष्मीः उपैतु मादेव सकः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वाणि नुद मे गृहात् गन्धद्वारां दुधाधर्षा नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहिं पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम् आपहस्त्रजन्तु स्निग्धानि चिक्लितवस मे गृहे नीचदेवीं नातरं श्रियं वासय मे कुले आर्द्रायः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्याहिरण्यमयीं लक्ष्मीं जातवेदोमे आवह आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्राहिरण्यमयीं लक्ष्मी जातवेदोमे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्दयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्च च श्रीकामः सततं जपेत पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यमलाभ्याम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे लभतां देवी सर्वकामांश देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पाद पद्ममयी सन्निधत्स्व पुत्रं पौत्रधनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मतं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे वैनतेय सोमं पिबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसीजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करि प्रसीद मह्यम्य विष्णुपत्नीं क्षमां देवी माधवी माधवप्रियं लक्ष्मीप्रिय सखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधात् शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम्। हरि ओम हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां चन्द्राहिरण्यमयीं लक्ष्मीं जातवेदोमे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्दयं
विन्दयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवे शिल्मा देवी जुषतां कासोस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ति तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायश्च बाह्य अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वानिर्नुद मे गृहात् गन्धद्वारां दुधाधर्षा नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहिं पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम् आपहस्त्रजन्तु स्निग्धानि चिक्लितवस मे गृहे नीचदेवीं नातरं श्रियं वासय मे कुले आर्द्रायः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदु मे आवह आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रा हिरण्यमयीं लक्ष्मी जातवेदु मे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्दयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्च च श्रीकामः सततं जपेत पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यमलाभ्याम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे लभतां देवी सर्वकामांश देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पाद पद्ममयी सन्निधत्स्व पुत्रं पौत्रधनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मतं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे वैनतेय सोमं पिबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसीजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करि प्रसीद मह्यम्य विष्णुपत्नीं क्षमां देवी माधवी माधवप्रियं लक्ष्मीप्रिय सखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधात शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम् हरि ओं हिरण्यवर्णा हरिणीं सुवर्णरजतस्त्रजां चन्द्रा हिरण्यमयीं लक्ष्मीं जातवेदो मे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्दयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवे शिल्मा देवी जुषतां कासोऽस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ति तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्य
आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षत बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्य अलक्ष्मीः उपैतु मादेव सकः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वानिर्नूद मे गृहात् गन्धद्वारां दुधाधर्षा नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहिं पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम् आपः स्रजन्तु स्निग्धानि चिक्लितवस मे गृहे नीचदेवीं नातरं श्रियं वासय मे कुले आर्द्रायः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदु मे आवह आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रा हिरण्यमयीं लक्ष्मी जातवेदु मे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्दयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्च च श्रीकामः सततं जपेत पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यमलाभ्याम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे लभतां देवी सर्वकामांश्च देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पाद पद्ममयी सन्निधत्स्व पुत्रं पौत्रधनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मतं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे वैनतेय सोमं पिबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसीजनिलये सरोजहस्ते धवलतरांशुक गन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करि प्रसीद मह्यम्य विष्णुपत्नीं क्षमां देवी माधवी माधव प्रियं लक्ष्मीप्रिय सखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधात शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम् हरि ओं हिरण्यवर्णा हरिणीं सुवर्णरजतस्त्रजां चन्द्रा हिरण्यमयीं लक्ष्मीं जातवेदो मे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्दयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवे शिल्मा देवी जुषतां कासोऽस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ति तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षत बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्य अलक्ष्मीः उपैतु मादेव सकः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वानिर्नूद मे गृहात् गन्धद्वारां
प्रजाभूतानां दुधाधर्षा नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहिं पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम् आपहस्त्रजन्तु स्निग्धानि चिक्लितवस मे गृहे नीचदेवीं नातरं श्रियं वासय मे कुले आर्द्रायः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदु मे आवह आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रा हिरण्यमयीं लक्ष्मी जातवेदु मे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्दयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्च च श्रीकामः सततं जपेत पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यमलाभ्याम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे लभतां देवी सर्वकामांश्च देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पाद पद्ममयी सन्निधत्स्व पुत्रं पौत्रधनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मतं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे वैनतेय सोमं पीबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसीजनिलये सरोजहस्ते धवलतरांशुक गन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करि प्रसीद मह्यम्य विष्णुपत्नीं क्षमां देवी माधवी माधव प्रियं लक्ष्मीप्रिय सखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधात शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम् हरि ओं हिरण्यवर्णा हरिणीं सुवर्णरजतस्त्रजां चन्द्रा हिरण्यमयीं लक्ष्मीं जातवेदो मे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्दयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवे शिल्मा देवी जुषतां कासोस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ति तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायश्च बाह्य अलक्ष्मीः उपैतु मादेव सकः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वानिर्नुद मे गृहात् गन्धद्वारां दुधाधर्षा नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहिं पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम् आपहस्त्रजन्तु स्निग्धानि चिक्लितवस मे गृहे नीचदेवीं
नातरं श्रियं वासय मे कुले आर्द्रायः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदुमे आवह आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रा हिरण्यमयीं लक्ष्मी जातवेदुमे आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोश्वान विन्दयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्च च श्रीकाम सततं जपेत पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यमलाभ्याम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे लभतां देवी सर्वकामांश देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पाद पद्ममयी सन्निधत्स्व पुत्रं पौत्रधनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मतं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे वैनतेय सोमं पीबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसीजनिलये सरोजहस्ते धवलतरांशुक गन्धमाल्य शोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करि प्रसीद मह्यम्य विष्णुपत्नीं क्षमां देवी माधवी माधव प्रियं लक्ष्मीप्रिय सखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधात शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम् हरि ओम हिरण्यवर्णा हरिणीं सुवर्णरजतस्त्रजां चन्द्रा हिरण्यमयीं लक्ष्मीं जातवेदुमे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्दयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवे शिल्मा देवी जुषतां कासोस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ति तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायश्च बाह्य अलक्ष्मीः उपैतु मादेव सकः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वाणि नुद मे गृहात् गन्धद्वारां दुधाधर्षा नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहिं पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम् आपहस्त्रजन्तु स्निग्धानि चिक्लितवस मे गृहे नीचदेवीं नातरं श्रियं वासय मे कुले आर्द्रायः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदुमे आवह आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रा हिरण्यमयीं लक्ष्मी जातवेदुमे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोश्वान विन्दयं पुरुषानहम्
यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् सुक्तं पञ्चदशर्च च श्रीकामः सततं जपेत पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यमलाभ्याम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे लभतां देवी सर्वकामांश्च देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पाद पद्ममयी सन्निधत्स्व पुत्रं पौत्रधनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मतं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे वैनतेय सोमं पिबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसीजनिलये सरोजहस्ते धवलतरांशुक गन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करि प्रसीद मह्यम्य विष्णुपत्नीं क्षमां देवी माधवी माधवप्रियं लक्ष्मीप्रिय सखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधात शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम् हरि ओं हिरण्यवर्णा हरिणीं सुवर्णरजतस्त्रजां चन्द्राहिरण्यमयीं लक्ष्मीं जातवेदो मे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्दयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवे शिल्मा देवी जुषतां कासोस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ति तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायश्च बाह्य अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वाणि नुद मे गृहात् गन्धद्वारां दुधाधर्षा नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहिं पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम् आपहस्त्रजन्तु स्निग्धानि चिक्लितवस मे गृहे नीचदेवीं नातरं श्रियं वासय मे कुले आर्द्रायः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदो मे आवह आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रा हिरण्यमयीं लक्ष्मी जातवेदो मे आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्दयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् सुक्तं पञ्चदशर्च च श्रीकामः सततं जपेत पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यमलाभ्याम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे लभतां देवी सर्वकामांश्च देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी
दलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पाद पद्ममयी सन्निधत्स्व पुत्रं पौत्रधनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मतं करोतु मे धनं अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनं इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे वैनतेय सोमं पीबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसीजनिलये सरोजहस्ते धवलतरांशुक गन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करि प्रसीद मह्यम्य विष्णुपत्नीं क्षमां देवी माधवी माधवप्रियं लक्ष्मीप्रिय सखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधात शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम् हरि ओं हिरण्यवर्णा हरिणीं सुवर्णरजतस्त्रजां चन्द्राहिरण्यमयीं लक्ष्मीं जातवेदोमि आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्दयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवे शिल्मा देवी जुषतां कासोस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ति तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायश्च बाह्य अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वाणि नुद मे गृहात् गन्धद्वारां दुधाधर्षा नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहिं पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम् आपहस्त्रजन्तु स्निग्धानि चिक्लितवस मे गृहे नीचदेवीं नातरं श्रियं वासय मे कुले आर्द्रायः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्याहिरण्यमयीं लक्ष्मीं जातवेदोमि आवह आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्राहिरण्यमयीं लक्ष्मी जातवेदोमि आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्दयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्च च श्रीकामः सततं जपेत पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यमलाभ्याम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे लभतां देवी सर्वकामांश देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पाद पद्ममयी सन्निधत्स्व पुत्रं पौत्रधनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मतं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे वैनतेय सोमं पीबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो
नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसीजनिलये सरोजहस्ते धवलतरांशुक गन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करि प्रसीद मह्यम्य विष्णुपत्नीं क्षमां देवी माधवी माधव प्रियं लक्ष्मीप्रिय सखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यं मा विधात शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम्. लक्ष्मी प्राप्ती, सुख, समाधान आणि समृद्धी मिळवण्यासाठी श्री सुक्तमचे नित्य नेमाने श्रवण किंवा पठन करा. दररोज आपल्या दैनंदिन कामाच्या वेळेसही आपण याचे श्रवण करू शकतो, ज्याने आपल्या घरात एक सकारात्मक ऊर्जा निर्माण होईल आणि लक्ष्मी प्राप्तीचा योग घडून येईल. आपल्या चॅनलवर जर नवीन असाल तर कृपया चॅनलला सबस्क्राईब करा, जेणेकरून नवीन व्हिडिओ आल्यास आपल्याला नोटिफिकेशन येईल. आणि सर्वांनी जास्तीत जास्त हा व्हिडिओ शेअर आणि लाईक करा. असेच स्तोत्रांचे, मंत्रांचे आणि माहितीपूर्वक व्हिडिओ बघण्यासाठी स्क्रीनवर दिलेल्या व्हिडिओजवर क्लिक करा. श्री स्वामी समर्थ.